ॐ श्रीकृष्णाय नमः ॐ कमलनाथाय नमः ॐ वासुदेवाय नमः ॐ सनातनाय नमः ॐ वसुदेवात्मजाय नमः ॐ पुण्याय नमः लीलामानुषविग्रहाय नमः ॐ श्रीवत्सकौस्तुभधराय नमः ॐ यशोदवत्सलाय नमः ॐ हरये नमः ॐ चतुर्भुजात्तचक्रासि गदाशार्गाद्युधायुधाय नमः ॐ नन्दनाय नमः ॐ श्रीशाय नमः ॐ नन्दगोपप्रियात्मजाय नमः ॐ यमुनावेगसंहरिणे नमः ॐ बलभद्रप्रियानुजाय नमः ॐ पूतनाजीवितहराय नमः ॐ शकटासुरभञ्जनाय नमः ॐ नन्दव्रजनानन्दिने नमः ॐ सच्चिदानन्दविग्रहय नमः ॐ नवनीतनटाय नमः ॐ अनगाय नमः ॐ नवनीतनवाहराय नमः ॐ मुचिकुन्दप्रसादकाय नमः ॐ षोडशस्त्रिसहस्रेशाय नमः ॐ त्रिभङ्गिने नमः ॐ मधुराकृतये नमः ॐ शुकभागमृताब्दवे नमः ॐ गोविन्दाय नमः ॐ योगिनाम्बतये नमः वत्सवाटचराय नमः ॐ अनन्ताय नमः ॐ धेनुकासुरभञ्जनाय नमः ॐ तृणीकृततृणावर्ताय नमः ॐ यमलार्जुनभञ्जनाय नमः ॐ उत्तालतालभेत्रे नमः ॐ तमलामलाकृतये नमः ॐ गोपगोपीश्वराय नमः ॐ योगिने नमः ॐ कोटिसूर्यसमप्रभाय नमः ॐ इलापतये नमः ॐ परं ज्योतिषे नमः ॐ यादवीन्द्राय नमः ॐ यदुद्वहाय नमः ॐ वनमालिने नमः ॐ पीतवाससे नमः ॐ पारिजातापहरकाय नमः ॐ गोवर्धनाचलोद्धर्ते नमः ॐ गोपालाय नमः ॐ सर्वपालकाय नमः ॐ अजाय नमः ॐ निरञ्जनाय नमः ॐ कामजनकाय नमः ॐ कञ्जलोचनाय नमः ॐ मधुग्ने नमः ॐ मधुरानाथाय नमः ॐ द्वारकानायकाय नमः ॐ बलिने नमः ॐ वृन्दावनान्तसञ्चारिणे नमः ॐ तुलसीधामभूषणाय नमः ॐ शमन्तकमणिर्हर्ते नमः ॐ नरनारायणात्मकाय नमः ॐ कुब्जाकृष्णाम्बरधराय नमः ॐ मायिने नमः परमपुरुषाय नमः ॐ मुष्टिकासुरचाणूरमल्लयुद्धविशारदाय नमः ॐ संसारवैरिणे नमः ॐ कंसारये नमः ॐ मुरारये नमः ॐ नरकान्तकाय नमः ॐ अनादिब्रह्मचारिणे नमः ॐ कृष्णाव्यसनकर्षकाय नमः ॐ शिशुपालशिरश्छेत्रे नमः ॐ दुर्योधनकुलान्तकाय नमः ॐ विदुराक्रूरवरदाय नमः ॐ विश्वरूपप्रदर्शकाय नमः ॐ सत्यवाचे नमः ॐ सत्यसङ्कल्पाय नमः ॐ सत्यभामरताय नमः ॐ जैने नमः ॐ शुभद्रापूर्वजाय नमः ॐ विष्णवे नमः ॐ भीष्ममुक्तिप्रदायकाय नमः ॐ जगद्गुरवे नमः ॐ जगन्नाताय नमः ॐ वेणुनादविशारदाय नमः ॐ वृषभासुरविध्वंसिने नमः ॐ बाणासुरकरान्तकाय नमः ॐ युधिष्ठिरप्रतिष्ठात्रे नमः ॐ बर्हिबर्हवतंसकाय नमः ॐ पादसारतये नमः अव्यक्ताय नमः ॐ गीतामृतमहोदधये नमः ॐ कालियफणिमाणिक्यरञ्जितश्रीपदाम्बुजाय नमः ॐ दामोदराय नमः ॐ यज्ञभोक्त्रे नमः ॐ दानवेन्द्रविनाशकाय नमः ॐ नारायणाय नमः ॐ ब्रह्मणे नमः ॐ पन्नगासनवाहनाय नमः ॐ जलक्रीडासमासक्तगोपीवस्त्रापहरकाय नमः ॐ पुण्यश्लोकाय नमः ॐ दानवेन्द्रविनाशकाय नमः ॐ तीर्थपादाय नमः ఓం ం వేదవేద్యాయ నమ నమః నమ సర్వతీత్మకాయ నమ సర్వ్రహరూపిణే నమ పరత్పరాయ నమ ఇది శ్రీకృష్ణాష్టోత్తర శతనామావళి సంపూర్ణం నా వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి షేర్ చేయండి సబ్స్క్రైబ్ చేయండి ఆఫర్ ప్రొడక్ట్స్ కోసం డిస్క్రిప్షన్లో ఇచ్చిన నా టెలిగ్రామ్ లింక్ని క్లిక్ చేయండి